श्री आर् शङ्कराचार्य विरचित श्रीरामपञ्चर कञ्जातपत्राय तलोचनाय कर्णावतं सोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय विद्युन्निबाम्बोध सुविग्रहाय विद्याधरैः संस्तुत वीरा नमोस्तु रामाय स लक्ष्मणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय पीताम्बलालङ्कृतमध्यकाय मरवन्दित मित्रे स्वभक्त जनस्य मात्रे नमोस्तु राय सलक्ष्मणाय नमो नमस्ते किल नमो नमस्ते चंद्र नमो नमस्ते रघुवंशजाय नमोस्तु राय सलक्ष्मणाय इन पंचरत्ना त्रिशन्यम यटे नर सर्वपाप विमुक्त सयाति परमा శ్రీ ఆదిశంకరాచార్య విరచిత శ్రీరామ పంచరత్నం సంపూర్ణం త్రీరామణం శుభాకాంక్షలు